गणेशपुराणम् भासनाखण्ड 3सप्ततितमोऽध्यायः। कृतवीर्यपुत्राय प्रवालक्षेत्रानुष्ठानं गणेशदर्शनं कृतवीर्येण सहस्रभुजानां च प्राप्तिः। इन्द्र उवाच गुरोपदिष्टं मन्त्रं जजापनियमेन सह ध्यायन् गजाननं देवं निष्ठामास्ताय नैष्टिकीम्। वायुभक्षो निराहारो लोष्टपाषाणसन्निभः एवं 12 वर्षाणि व्यतीतानि तपस्यतः। हस्तपादविहीनस्य बालकस्य महात्मनः निर्वाणं तस्य तद्दृष्ट्वा 12 गजाननः तडागमध्याद् उत्तस्थो प्रवालमयमूर्तिगः। उवाच सम्मुखो भूत्वा निष्ठाभक्तिसुतोषितः। गणेश उवाच निर्जनेऽस्मिन् वने यस्मात् सिंहव्याघ्र निषेविते निकुञ्जबहुले तिष्ठत् यतो 12 वार्षिकम्। अतस्तेऽहं वरं दास्ये शृणु यत्ते मनोगतम्। श्रुत्वा वाणीं तदुदिता मास्तितो देहभावनाम्। कृतवीर्यसुतो नत्वा प्रोवाच द्विरधाननम्। शृण्वत्सु सर्वमुनिषो विमानस्थेषु भूरिशः। पुत्रोवाच त्वत्पादयुगले देव भक्तिरव्यभिचारिणी। अस्तु मे सततं नान्यत् उत्साहो मे प्रयाचिम। तथापि याचे देवेश पितृसन्तोषहेतवे। शरीरे चारुतां देहि सर्वसन्तोषकारिणी। इन्द्र उवाच श्रुत्वा वाक्यं तदीयं तु मायावी स गजाननः। अणिमाणं समास्थाय विवेशोदरमादरात्। तस्मिन् प्रविष्टे पुत्रोऽसौ दिव्यदेहो भवन् नृप। सहस्रभुजवान्जातः कृतवीर्यात्मजस्तदा। ऋजुपादद्वययुतः स्थितः पर्वतसन्निभः। ववर्षो पुष्पवर्षाणि देवादेवर्षयोऽपि च। तुष्टुस्तं च देवं च गीतवादित्रनिस्वनैः। जगर्जकार्तवीर्योऽसौ सहस्रभुजमण्डितः। तस्य शब्दं समाकर्ण्य घनगर्जितसन्निभम्। समवर्ती वृषत्रस्तः परेषां गणना कुतः। पृथिव्यां सर्वराजानः समकपन्त तद्भयात्। अयं 500 बाणान् संग्रामे मोचयेदिति। ब्रह्मादयस्ततो यानात् उत्तीर्याथ तमब्रुवन्। स्मरणात् तव देवानां प्राप्तिः स्यात् गतवस्तुनः। हृदिस्थं सर्वलोकानाम् आमयं त्वं विनेष्यसि। यतः साक्षात् विष्णुरूपः सहस्रार्जुनसंज्ञया। 3 लोकेषु विख्यातो
यावत्कल्पं भविष्यसि सदुत्राणि च निरतः शरणागतपालकः विजेता सर्वशत्रूणां पृथिवीमण्डलाधिपः इति नानावरान् दत्त्वा पिदधुर्देवतागणः हस्त्यश्वनरयानानि छत्रच्चामरदीपिकाः रथानुपायनान्यन्यान् याजह्रुरखिलान् नृपाः ततः संस्थापयामास महाप्रासादमध्यगां प्रावालीं गणनाथस्य मूर्तिं द्विजपुरःसरः प्रवालगणपश्चेते तस्य नाम ददुर्द्विजाः ददौ ग्रामान् ब्राह्मणेभ्यः पूजायै स्थापिताश्रये प्रवालक्षेत्रमिति तत् पप्रते भुवि सिद्धिदम् तत्र शेषोद्धरां धर्तुम् अनुष्ठानपरोऽभवत् प्रापत्तस्मात् गणेशात्तु वरान् बहुतरानपि धरणसामर्थ्यं सर्वज्ञात्वं तथैव च मूर्ध्ना सहस्रं श्रैष्ठ्यं च नवनागकुलेष्वपि अतिसन्तुष्टमनसा तेन यत् स्थापितं पुरा धरणीधर इत्येवं द्वितीयं नाम पप्रथे स्मरतां शृण्वतां चापि सर्वकामफलप्रदम् सम्पूज्य सर्वान् द्विजपुङ्गवांस्तान् राज्ञश्च सर्वान् अनुपृच्य चैतान् सहस्रबाहुर्नगरं स्वकीयं द्रष्टुं स्वमाता पितरावथागात् जघर्षतुस्तौ तं दृष्ट्वा नगरं च तथाविधम् जघर्षतुस्तौ तं दृष्ट्वा नगरं च तथाविधम् ददत्तुर्द्विजमुख्येभ्यो नानादानानि सर्वशः इन्द्रोवाच अभ्यधापितो सङ्कष्टचतुर्थी माहि माधभूतः कृतवीर्यसुताच्छायं मृत्युलोकं गतः शुभः अनोभूतसुरगणैश्चन्द्रसेनादिभिर्नृपैः अतिपुण्यतमश्चायं स्मरणादपि सिद्धिदः एतत्प्रसादात् सम्प्राप्ता रावणेनाकिलाज्ञता एतत्प्रसादात् सम्प्राप्तं पुरा राज्यं च पाण्डवैः एतद्व्रतस्य यत्पुण्यं हस्ते मे दीयते यदि तदैव तद्विमानं तु प्रचलेदमरावती क उवाच इति शक्रमुखास्तस्य व्रतस्य महिमा श्रुतः शूरसेनेन भूपेन स्वानन्दाब्धो निमज्जताम् वन्दिते पादकमले शक्रस्य प्रतिगर्जिता तमुवाच ततः प्रीतः शूरसेनो नृपोत्तमः श्रुत्वा कथां दिव्यरूपां चतुर्थीव्रतसम्भवां स उवाच फलितं पूर्वपुण्यं मे येनाश्राविदृशं व्रतम् न ह्येतस्मात् पुण्यतरं त्रिषु लोकेषु किञ्चन इत्युक्त्वा शक्रमारेभे व्रतं कर्तुं
कर्तुं स्वयं ततः इत्युक्त्वा शक्रमारेभे व्रतं कर्तुं स्वयं ततः। इति श्रीगणेशपुराण उपासनाखण्डे चतुर्थीव्रतमाहात्म्यं नाम 370तमोऽध्यायः।